अथ द्वाविंशोऽध्यायः। राजोवाच यदेतद् भगवत आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशिनाम् अभिमुखं प्रचलितं च अप्रदक्षिणं भगवतोपवर्णितम् अमुष्य वयं कथम् अनुमिमीमहीति। स होवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेष्वप्युपलभ्यमानत्वाद् एवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिः अन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलभ्यमानत्वात्। स एष भगवान् आदिपुरुष एव साक्षान्नारायणो लोकानां स्वस्तय आत्मानं त्रयीमयं कर्मविशुद्धिनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्तादिषु ऋतुषु यथोपजोषं ऋतुगुणान् विदधाति। तमेतमिह पुरुषास्त्रय्या विद्यया वर्णाश्रमाचारानुपथा उच्चावचैः कर्मभिराम्नातैर्योगवितानैश्च श्रद्धया यजन्तो अंजसा श्रेयः समधिगच्छन्ति। अथ स एष आत्मा लोकानां द्यावा पृथिव्योरन्तरेण नभोवलयस्य कालचक्रगतो 12 मासान् भुङ्क्ते राशिसंज्ञान् संवत्सरावयवान् मासः पक्षद्वयं दिवा नक्तं चेति सपादर्क्षद्वयमुपदिशन्ति यावता षष्ठमंशं भुञ्जीत स वै ऋतुरित्युपदिश्यते संवत्सरावयवः। अथ च यावतार्धेन नभोवीथ्यां प्रचरति तं कालमयनमाचक्षते। अथ च यावन्नभोमण्डलं सह द्यावा पृथिव्योर्मण्डलाभ्यां कार्त्स्न्येन सह भुञ्जीत तं कालं संवत्सरं परिवत्सरम् इडावत्सरम् अनुवत्सरं वत्सरमिति भानोर्मान्द्यशैघ्र्यसमगतिभिः समामनन्ति। एवं चन्द्रमा अर्कगभस्तिभ्य उपरिष्टाल्लक्षयोजनत उपलभ्यमानो अर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं सपादर्क्षाभ्यां दिनेनैव पक्षभुक्तिम् अग्रचारी द्रुततरगमनो भुङ्क्ते। अथ चापूर्यमाणाभिश्च कलाभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षा परपक्षाभ्यां वितन्वानः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं 30 मुहूर्तैर्भुङ्क्ते। य एष षोडशकलः पुरुषो भगवान् मनोमयो अन्नमयो अमृतमयो देवपितृमनुष्यभूतपशुपक्षी सरीसृपवीरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। तत उपरिष्टात् 3,00,000 नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सहाभिजिताष्टाविंशतिः। तत उपरिष्टादुशना 2,00,000 उपलभ्यते पुरतः पश्चात् सहैव वार्कस्य शैघ्र्यमान्द्यसाम्याभिर्गतिभिरर्कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयंश्चारेणानुमीयते स वृष्टिविष्टम्भग्रहोपशमनः। उशनसा बुधो व्याख्यातस् तत उपरिष्टात् 2,00,000 बुधः सोमसुत उपलभ्यमानः प्रायेण शुभकृद् यदा अर्काद् व्यतिरिच्येत तदातिवाताभ्रप्रायानावृष्ट्यादिभयमाशंसते। अत ऊर्ध्वमङ्गारकोऽपि योजनलक्षद्वितय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षैरेकैकशो राशीन् 12 यदि न वक्रेणाभिवर्तते प्रायेण अशुभग्रहो अघशंसः। तत उपरिष्टात् 2,00,000 भगवान् बृहस्पतिरेकैकस्मिन् राशौ परिवत्सरं चरति यदि न वक्रः स्यात् प्रायेण अनुकूलो ब्राह्मणकुलस्य। तत उपरिष्टाद् योजनलक्षद्वयात् प्रतीयमानः शनैश्चर एकैकस्मिन् राशौ 30 मासान् विलम्बमानः सर्वानेवानुपर्येति तावद्भिरनुवत्सरैः प्रायेण हि सर्वेषाम् अशान्तिकरः। तत उत्तरस्माद् ऋषय 11,00,000 उपलभ्यन्ते य एव लोकानां शमनुभावयन्तो भगवतो विष्णोर्यत् परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रवर्णने 22 अध्यायः।